ॐ श्री मातृये नमः श्री गायत्री अम्मा वारियొక్క স্তোত্রম্ নমস্তে দেবী गायत्री सावित्री त्रिপদেক্ষরি अजरे അമரே মাতা ত্রাহিমাং ভবসাগরাৎ নমস্তে সূর্যসংகாসে সূর্যসavitrike মলে ব্রহ্মবিদ্যা महाविद्ये वेदमातार् नमोऽस्तु ते अनन्तकोटिब्रह्माण्डव्यापिनी ब्रह्मचारिणि नित्यानन्दे महामाये परेशानी नमोऽस्तु ते त्वं ब्रह्मा त्वं हरिः साक्षात् मित्रस्त्वं वरुणस्त्वं च वा मग्नी रस्वी नू बगहा पुषार्यमा पितरो नागयक्षामचा गंदर वापसर गणा रक्षो भूतपिसाचा चा परमेश्वरी रुग्या विद्याच अथर्वाङ्गिरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वां महेश्वरी तत्सद्ब्रह्मस्वरूपा त्वं किञ्चित् सदसदात्मिका परात्परेसि गायत्री नमस्ते मातरम्बिके चन्द्रकलात्मिके नित्ये कालरात्रिस्वदेश्वरे स्वाहकारेऽग्निवक्त्रे त्वाम् नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम् सरस्वती नमस्तुभ्यं तुरी ब्रह्मीण क्षमस्व तो दिने दिने इति श्रीमद् दिनेद्वशिष्ठ संहितायां श्री गायत्री स्तोत्रम नम ओम श्री गायत्री दिव्य नमः